ఓం శ్రీ గురుభ్యో నమః. హరి ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనః శృణ్వన్నోతిభిः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रयवतु. गणेशाय नमः. सरस्वत्यै नमः. श्रीगुरुभ्यो नमः. हरि ओम नमो भगवते रुद्राय. ओम नमस्ते रुद्रमन्यवौतो तैषवे नमः. नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः. या तयुषुः शिवतमा शिवं बभूवते धनुः. शिवा शरव्या या तवतया नो रुद्रमृडय. या ते रुद्रशिवा तनूरघोरा पापकाशिनी. तया नस्तनुवासन्तमया गिरिशन्ताभिचाकशी. यामिषुं गिरिशन्तहस्ते बिभर्ष्यस्तवे. शिवाङ्गिरिधृतां कुरु माहि गुंसीः पुरुषं जगत्. शिवेन वचसा त्वा गिरिसाच्छा वदामसि. यथा नः सर्वमिज्जगद यक्ष्मगुं सुमना असद्. अद्यवोचदधिभक्ता प्रथमो देव्योऽभिषग्. अहीगुश्च सर्वाञ्जम्भयन् सर्वा आश्चयातु धान्यः. असौ यस्ताम्रो अरुण उत बभ्रुस्तु मङ्गलः. ये चेमागुं रुद्रा अभितो दिक्षु श्रुता सहस्रतो वै शागुं हेड ईमहे. असोप्यो वसर्पथि नीलग्रीवो विलोहितः. उतैनं गोपा अदृशन्नदृशन्नुदहार्यः. उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः. नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे. अथो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः. प्रमुञ्च धन्वनस्त्वमुभयोरात्नियोर्ज्याम्. याष्टते हस्तैषवः पराता भगवो वप. अवतत्यधुनुस्त्वगुं सहस्राक्षसुदेषु दे. निशीर्य शल्याणां मुखा शिवो नः सुमना भवा. विज्यन्धनुकपर्तिनो विशल्यो बाणवागुम् उत. अनेतन्नस्येषव आभुरस्य निसङ्गतिः. याते हेदिर्मीडुष्टमहस्ते बभूवते धनुः. तयास्मान् विश्वदस्त्वमयक्ष्मया परिभुजा. नमस्ते अस्त्वायुधायानादताय दृष्णवे. उपाभ्यामुदते नमो बाहुभ्यां तव धन्वने. परिते धन्वनो हेतिरस्मान् प्रणक्तो विश्वतः. अथो येषु दुष्टवारे अस्मन्निदेहितम् शम्भवे नमः. नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः. ओम हर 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 ओम नमः सोमाय च रुद्राय च नमस्ताम्राय च ऋणाय च नमः शंघाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो अंतरे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शंभवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रथरणाय चोत्तरणाय च नमः आतार्याय च लाभ्याय च नमः षष्प्याय च फेन्याय च नमः शिखत्याय च प्रभाख्याय च. ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम्. उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्. ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम्. उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्. ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम्. उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्. सञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च
वत्सश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे प्रेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविश्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे श्रीरञ्च मे लयश्च मरुतञ्च मे अमृतञ्च मे यक्ष्मञ्च मे नामयश्च मे देवातुश्च मे दीर्घायुध्वञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे ॐ जातवेदसे सुनवामसो ममराथि हतोनितः दिवेदः स नः परिषदति दुर्गानि विश्वानावेव सिन्धुं दुरितात्यग्ने तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयानभ्यो अस्मान् स्वस्तिभिरति दुर्गानि विश्वा ओश्च पृथ्वी बहुलान उर्वी भवातोकायतनयाय संयो विश्वानिनो दुर्गः जातवेदस्यं दुन्दनावादुरितादिवर्षे अग्ने त्रिवन्मनसा गृणानोऽस्माकं बोध्यविदा तनूनाम् कर्दनाजितगं सहमानमुग्रमग्निगं हुवेम परमात्सदस्तात् सरः परिषद दुर्गानि विश्वाशामद्देवोऽतिदुरिताद्यग्ने रत्नोशिवेढ्योद्वरेषु सनाथोधानव्यज्जतस्य वाञ्छाग्निर्धनुमं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमहिजो निषिक्तं तमेन्द्रविष्णोरणिसञ्चरेम आकस्य पृष्ठमपि सम्पदा नो वैष्णवें लोकहेमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो प्रचोदयात् कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशो परेण नाघं निहितं गुहायां विभ्राजतेत यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्था सन्न्यासयोगाद्यतयः शुद्धसत्त्वा ते ब्रह्मलोके धुपरान्तकाले परामृता परिमुच्यन्ते सर्वे सहरं विपापं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यसग्रस्तं तत्राभिहरं गगनं विशोकस्तस्मिन् यदन्तस्तदुपाधितव्यम् यो वेदादो स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्य महेश्वरः शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः गणेश शरणं शरणं गणेश
शंकर हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम
सिंधु विठ्ठला जय। शांति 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 समस्त लोका सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु। शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की।